एकनिमिषम् इदानीं दृश्यते वा? अथ अष्टाध्यायी सूत्रपाठः चतुर्थोऽध्यायः द्वितीयः पादः। तेन रक्तं रागात् तेन रक्तं रागात् तेन रक्तं रागात् लाक्षारोचना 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 शकलकर्दमाठक् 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 नक्षत्रेण युक्तः कालः नक्षत्रेण युक्तः कालः नक्षत्रेण युक्तः कालः लुभविशेषे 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 संज्ञायां श्रवणा संज्ञायां श्रवणा संज्ञायां श्रवणा श्रवणाश्वत्थाभ्यां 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 द्वन्द्वाच्छः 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 दृष्टं साम दृष्टं साम दृष्टं साम कलेर्ढक् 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 वामदेवाड्युड्यौ वामदेवाड्यड्यौ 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 परिवृतो रथः परिवृतो रथः परिवृतो रथः पाण्डुकम्बलादिनिः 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 द्वैपवैयाघ्रादै द्वैपवैयाघ्रादन् द्वैपवैयाघ्रादन् कौमारापूर्ववचने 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 तत्रोद्धृतममत्रेभ्यः तत्रोद्धृतममत्रेभ्यः स्थण्डिलाच्छयितरिव्रते स्थण्डिलाच्छयितरिव्रते संस्कृतं भक्षाः संस्कृतं भक्षाः संस्कृतं भक्षाः शूलोखाद्यत् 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 दध्नष्ठक् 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 उदश्वितोऽन्यतरस्याम् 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 क्षीराढ्ढञ् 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 सास्मिन् पौर्णमासीति संज्ञायाम् सास्मिन् पौर्णमासीति संज्ञायाम् सास्मिन् पौर्णमासीति संज्ञायाम् आग्रहायण्यश्वत्थाठक् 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 विभाषा फाल्गुनी श्रवणा कार्तिकी
कार्तिकी चैत्रीभ्यः विभाषा फाल्गुनी श्रवणा विभाषा फाल्गुनी विभाषा फाल्गुनी श्रवणा कार्तिकीश्चित्रेभ्यः चैत्रेभ्यः विभाषा फाल्गुनी श्रवणा कार्तिकी चैत्रेभ्यः सास्य देवता दास्य देवता कस्येत् कस्येत् शुक्राद्घन् शुक्राद्धन् अपोनप्त्रपान्नप्तृभ्याङ्घः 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 So naptr plus a, what will become? It will become naptra. So aponaptrapanaptrabhyangha. अपोनप्त्रपान्नप्तृभ्याङ्घः अपोनप्त्रपान्नप्तृभ्याङ्घः Chacha छच महेन्द्राद्घाणौ च महेन्द्राद्घाणौ च सोमाट्यन् सोमाट्यन् वायुवृतुपितृषसो यत् वायुवृतुपितृषसो यत् पितृषसा. So pitru plus ushasah. So it will become pitrusasah. So pitrushaso yat. वायुवृतुपितृषसो यत् द्यावा पृथिवी शुनासीर मरुत्वदग्नि सोम वास्तोष्पतिगृहमेधाच्छच वास्तोष्पतिगृहमेधाच्छच अग्नेर्ढक कालेभ्यो भववत् महाराज प्रोष्ठपदार्थं पितृव्यमातुलमातामह पितामहाः मातुलमातामह पितामहाः पितृव्यमातुलमातामह पितामहाः तस्य समूहः भिक्षादिभ्योण गोत्रोक्षन् गोत्रोक्षोष्ट्र उरभ्र राजराजन्य राजपुत्रवत्स
राजपुत्रवत्स राजपुत्रवत्स मनुष्याजाद उई मनुष्याजात उन केदाराद्यञ्च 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 ठञ् कवचिनश्च ठन् कवचिनश्च धन्यवादः सम्यक् उक्तवती इदानीं ये केऽपि वक्तुम् इच्छन्ति कृपया हस्तं प्रसारयन्तु those who want to chant please raise your hands श्रूयते वा तर्जनी मत्वा न नमस्कारः महोदय I will like to chant तृतीय अध्यायः प्रथमः पादः from 1 to 62. First you chant 60 will not be possible 1 to 40 you try. Okay. प्रत्ययः परश्च आद्युदात्तश्च अनुदात्तौ सुप्पितौ गुप्तुज्भ्यः सन् मान् बददांशान्भ्यो दीर्घश्चाभ्यासस्य धातो कर्मणसमानकर्तृकादिच्छायां वा सुप आत्मनः क्यच काम्यच्च उपमानादाचारे कर्तुक्यं सलोपश्च वृषादिभ्यो भूव्यच्वेर्लोपश्च हलः लोहिताजिडाजिभ्यः क्यश कष्टाय क्रमणे कर्मणो रोमन्थतपोभ्यां वर्तिचरोः बाष्पोष्मभ्यामुद्वमने शब्दवैरकलहाभ्रकण्वमेघेभ्यः करणे सुखादिभ्यः कर्तृवेदनायां नमो वरिवश्चित्रङः क्यच पुच्छभाण्डचीवराण्णिङ मुण्डमिश्रश्लक्ष्णलवणव्रतवस्त्रहलकलकृततुस्तेभ्योऽणि च धातोरेकाचोहलादे क्रियासमभिहारेयं नित्यं कौटिल्ये गतौ लुपसदचर जप जब दह दशगृभ्यो भावगर्हायां सत्यापपाशरूपवीणातूल श्लोकसेन उमत्वच वर्म वर्णचूर्णचूरादिभ्योऽणि च हेतुमति च कण्वादिभ्यो यक गुपुधूपविक्षिपणिपनिभ्य आयः ऋतेरीयं कमेर्णिङ आयादय आर्धधातुके वा सनाद्यन्ता धातवः शतासि लुलुटोः सिब्बहुलं लेटि कास् प्रत्ययादाम मन्त्रे लिटि इजादेश्च गुरुमतोऽनृच्छः दयायासश्च उषविदजागृभ्योऽन्यतरस्यां ह्रीः भ्रुवां श्लुवच्च कृञ्चानुप्रयुज्यते लिटि विदां कुर्वन्त्वित्यन्यतरस्यां धन्यवादः धन्यवादः मीनाक्षी वैकलत्तूर Namaste. Namaste. I will chant from 81 to 120. Sure. Krayadibhyasna sanbustunbuskanbuskunbughribhyasnuscha halascha sanajjau chandasi halasna sanajjau
छन्दसिषाय जपि व्यत्ययो बहुलं तपस्तपः कर्म कस्यैव लिङ्ग्याशिष्यं लिङ्ग्याशिष्यं कर्मवत् कर्मणा तुल्यक्रियः तपस्तपः कर्म कस्यैव स्क्रीन् प्लीज न दुहस्नुनां यक्षिणौ कृषिरजो प्राचांशन् परस्मैपदं च धातोः तत्रोपपदं सप्तमीस्थम् स्क्रीन् प्लीज कृततिं वासरूपो स्त्रियां कृत्याः तव्यत्तव्यानीयरः अचोयत् पोरधुपदात् शकिसहोश्च गदमदचरयमश्चानुपसर्गे अवद्यपण्यवर्यागर्ह्यपणितव्यानिरोधेषु वह्यं करणम् अर्यस्वामि वैश्ययोः उपसर्या काल्या प्रजने अजर्यं संगतं वदस्सुतिक्यप्च भुवो भावे हनस्तच एतिस्तुषा वृदृजुषक्यप् मृदुपदाच्छाक्लृपि श्रितेः ईचखनः मृजोऽसंज्ञायां मृजेर्विभाषा राजसूय सूर्यमृषोद्यरुच्य कुप्यकृष्ट पच्य व्यत्ययाः विद्योद्यौ नदे पुष्यसिद्ध्यौ नक्षत्रे विपूविनीय जित्यमुञ्जकल्कहलिषु प्रत्यपिभ्यां गृहेश्छन्दसि पदास्वैरिबाह्यापक्ष्येषु च विभाषाकृवृषोः युग्यं च पत्रे अमावस्यदन्यतरस्याम् छन्दसि निष्टर्क्य देवहूतप्रणीयोन्नियोच्छ्य छन्दसि निष्टर्क्य देवहूतप्रणीयोन्नियोच्छिष्यमर्यस्तर्यद्वर्य खन्यखान्य देवयज्ञ पृच्छ्य प्रतिशीव्य ब्रह्मवाद्य भाव्यस्तव्योपचाय्या प्रीडानि sorry I didn't practice this sutra once yeah I have to practice रिहलोर्ण्यते ओरावश्यके आसूय वपिरपि लपित्रपि चमश्चः आनाय्यो नित्ये प्राणाय्यो सम्मतौ पाय्य सन्नाय्य निकाय्य दाय्य मान हविर्निवासा सामिधेनीषु क्रतौ कुण्डपाय्य सञ्चाय्यौ so my request to you Meenakshi Bhagini is from 121 you have to practice. Oh, I will practice. Dhanyawada. Thank you. Akhila Bhagini. नमस्ते महोदय तृतीयाध्यायस्य प्रथमपादम् आरम्भतः वदामि 50 सूत्राणि प्रत्ययः परश्च आदातश्च अनुदातौ सुप्तितौ गुप्तिच्किद्भ्यः सन् मान् बधदांशान्भ्यो दीर्घश्चाभ्यासस्य धातोः कर्मणः समानकर्तृकादिच्छायां वा
सुपात्मनः च काम्यच्च उपमानादाचारे कर्तुः क्यङ्सलोपश्च भृशादिभ्यो भुव्यच्वेलोपश्च हलः लोहितादिडादिभ्यः क्यश कष्टाय क्रमणे कर्मणो रोमन्थतपोभ्यां वर्तिचरोः बाष्पोष्मभ्यामुद्वमने शब्दवैरकलहाभ्रकण्डमेघेभ्यः करणे सुखादिभ्यः कर्तृवेदनायां नमो वरिवश्चित्रंगः च उच्छभाण्डजीवराण्णिं मुण्डमिश्रश्लक्ष्णलवणव्रतवस्त्रहलकलकृततुस्तेभ्यो णिच तावदेव महोदय। धन्यवादाः। कल्याणी किमपि वदति 20 सूत्राणि 3.1.1 तः वदामि। अस्तु भवतु। प्रत्ययः परश्च आद्युदात्तश्च अनुदात्तौ सुप्पितौ गुप्तिच्किभ्यः सन् मान् बधदांशान्भ्यो दीर्घश्चाभ्यासस्य धातोः कर्मणः समानकर्तृकादिच्छायाम्ब सुपात्मनः केच काम्यच्च उपमानादाचारे कर्तुः क्यङ्सलोपश्च भृशादिभ्यो भुव्यच्वेर्लोपश्च हलः लोहितादिडाज्भ्यः क्यश कष्टाय क्रमणे कर्मणो रोमन्थतपोभ्यां वर्तिचरोः बाष्पोष्मभ्यामुद्वमने शब्दवैरकलहाभ्रकण्वमेघेभ्यः करणे सुखादिभ्यः कर्तृवेदनायां नमो वरिवश्चित्रंगः केच पुच्छभाण्डचीवराण्णिं मुण्डमिश्रश्लक्ष्णलवणव्रतवस्त्रहलकलकृततुस्तेभ्यो णिच धातोरेकाचो हलादेः क्रियासमभिहारेयं नित्यं कौटिल्ये गतौ लुपसदचरजपजभदः दशगृभ्यो भावगर्हायां सत्यापपाशरूपवीणातूलश्लोकसेना लोमत्वचवर्मवर्णचूर्णचुरादिभ्यो णिच हेतुमति च कण्वादिभ्यो यक् कुपूधूपविच्छिपणिपनिभ्य आयः ऋतेरीयं कमेर्निङ् आयादय आर्धधातुकेव सनाद्यन्ताधातवः स्यतासीलृटोः सिब्बहुलं लेटि कास् प्रत्ययादाममन्त्रे लिटि इजादेश्च गुरुमतो नृच्छः दयायासश्च उशविदजागृभ्योऽन्यतरस्यां भीह्रीभृहुवां श्लुवच्च क्रीचानुप्रयुज्यते लिटि विदाङ्कुर्वन्त्वित्यन्यतरस्याम् तावदेव। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। श्वः पुनः मेलिष्यामः। धन्यवादाः।